புளியம்புள்ளி महाविष्णुमायस्वामी दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीनारद भगवान् ऋषिः अनुष्टुप् छन्दः श्रीपुलियम्पुल्लि विष्णुमायस्वामी परमात्मा देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम्। श्रीपुलियम्पुल्लि विष्णुमायस्वामी प्रसादसिद्ध्यर्थे जपे विनियोगः। ह्रामित्यादिषडङ्गन्यासः। भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानम् कार्वर्णं कोमलाङ्गं कनकमणिलसल्तृक्किरीडोज्ज्वलाभम् कार्वेणी चन्द्रफालं सरसिजनयनं पुञ्जिरिपूमुखाब्जम् सर्वाङ्गं स्वर्णभूषा परिलसितमयं तोत्रवेत्राभिरामम् सर्वज्ञं ध्यायते मां परमशिवसुतं श्रीपुलियम्पुल्लि महाविष्णुमाया। ॐ विष्णुः पुलियम्पुल्लि विष्णुमाया महारूपो शिवपुत्रो जनप्रभु विश्वतः परमाध्यक्ष विश्वनाथ विशेषदृक् करजधारी सुराध्यक्ष सोममौलीशनन्दनः कामदः सकलः साक्षी विरूपाक्षप्रदर्दनः कामेशः कोमलाङ्गश्च केशवः करुणाकरः कल्याणी वरदाङ्गश्री कल्याणफलदायकः सर्वशास्त्रपुराणश्च स्थाणुश्च भूतनायकः सुरार्चितः सुराधीशो शूरशौरिर्जनेश्वरः जटाधरो विक्रमाङ्गो जनसेवनतत्परः जितामित्रो विघ्ननाशो जानकीशः कर्मभटः ब्रह्मिष्ठो कर्मनिरतो ब्रह्मानन्दनन्दनः ब्रह्मादिवेद्य ब्रह्मज्ञो ब्रह्मकृद्ब्राह्मणप्रियः जलन्धररिपुज्येष्ठो ज्येष्ठराजादिसेवितः जलप्रियो जन्महीनो जालन्धरपीठस्थितः पार्वतीतनयः शम्भु पवनानलसंयुतः पद्मनयनः पावनः परमैश्वर्यदायकः वेत्रधर चारुकेश सूत्रशोभितकन्धरः गोत्रदेवगुरुश्रेष्ठ गात्रभूषितसुवेशः सूर्यतैजसः शोभाङ्गो सूर्यचन्द्रवरनेत्रः आर्यवंशप्रभुप्रोक्त कार्यकारणविशेषः। नामपारायणप्रीत नन्दिकेशः सुरक्षणः कामेशमहिषीवन्द्य कान्तारकुलदेवता कम्बुग्रीवो गणाध्यक्षो कामसञ्जीवनौषधी कालकण्ठो कामदहनो कामारितनयो निधिः नाट्यप्रियो नाट्यरूपो नाट्यरूपावतारकः नक्षत्रो नीलचिकुरो चातनामधेयवतारकः स्थूलकर्णस्थूलबाहो स्थरस्थिर्विचक्षणः स्थावराङ्गो अचलाङ्गः सकलतन्त्रविशेषः अग्रजो आदिशेषश्च अंशुमानभिमानकः अनिर्विण्णो प्रमेयश्च अन्तर्यामी अनुत्तमः मूलाधाराम्बुजावासो मूलप्रकृतिरूपिणः मूलविद्या मूल्याधिष्ठितप्रवरः स्वाधिष्ठानाम्बुजगतः वारिवाहगुणाश्रयः स्वस्ति कृत्स्वस्ति भुक्स्वस्ति कामी दुःस्वप्ननाशनः मणिपूरकचक्रवस्थः अचलाग्निज्वालामुखः मणिद्वीपान्तर्गतः श्रीचक्रराजप्रजापतिः। अनाहताब्जनिलयो वायुवाहनधर्मजः। अनन्यपुण्डरीकाक्ष प्राणदापन्नतारकः। विशुद्धिकमलश्रेष्ठो वाग्मी हुङ्कारनायकः। विशुक्रमफलदानघो वीरशूरपराक्रमः। आज्ञानपीठस्थपापारी विज्ञानफलदायकः। आञ्जनेयात्मरसज्ञो आयुर्वर्धनकारकः। सहस्राराम्बुजगतः तप्तसोमाब्जलोचनो। सुमुखो सुपर्णो वरः सप्तस्वरेश सद्गुरुः। मुमुक्षुर्मोहनिर्भिन्नो महाप्रलयसाक्षकः। मुक्तिप्रदो मुक्तिरूपो मुक्ताभरणभूषितः। सोमनाथो लोकनाथ सामगानशुभेक्षणः। सारमतीशूरसिंह पुळियम्बुळ्ळिविष्णुमायपरायणः। भूतावासो मधुप्रीतो वेदसंरक्षणाच्युतः। भूमिवन्द्यो भगाराध्यो कौळमार्गसुतत्परः। देवेशो दण्डनीतीशो द्रोहिनाशक अंशुमान्। देवसेनापतिर्नेता देवासुरनन्दनः। भुवनेश्वरी सम्प्रीत वीतशोककलामृतः। भूतिविज्ञानकलिका सोमरसार्घ्यतत्परः। कुन्दारण्यमहाभागा कूळिवाकाप्रियङ्करः। महाभोगसमाराध्या भगाराध्यो बृहत्तनुः। डाकीनड्डम्बुनाशश्च डामर्यादिविराजितः। डमरूनादसम्प्रीतो सूर्यतेजः सुप्रसन्नः। देवाराध्य ऋषिश्रेष्ठ दक्षिणाम्नायमङ्गलः। देवादिदेवतनयो नारदाह्लादपिङ्गलः। पायसान्नप्रियार्होः प्रत्येकपूजाफलदः। पाशहस्तः पाशनाडी पेशलो परमानन्दः। नारदप्रेमभरतो भारतखण्डताण्डवः। दामधरो दानकरो बालदामोदरः सहः। आदित्यरूपो भेद्यश्च ग्रहणसूमधारी। आदिशेषच्छत्रहितो आदिनारायणरूपः। शैवः शैवक्रियाकर्म शक्तिः शाक्तेयकर्मणः। शास्त्रवतारकः पुण्य शार्ङ्गधनूरूपधरः। युवराजो युवप्रजः प्रजातत्परसेवकः। योगो योगफलदो योगिवर्ययोगेश्वरः। पञ्चप्राणप्रियदर्श पञ्चभूतसमन्वितः। पञ्चाब्धिः पञ्चाग्निश्च पञ्चाङ्गसुगुणान्वितः। पञ्चब्रह्मः समाराध्य पञ्चहस्तेन पूजितः। पञ्चबाणविरिञ्जात्मा पञ्चामृतसागरेशः। विश्वमूर्तिः विश्वकीर्तिः विश्वदर्पार्तिमोचकः। विश्वेश्वरकृपास्फूर्ति श्रीमद्भागवतेश्वरः। निश्चयाङ्गो निश्चिताज्ञो निश्चयच्छिन्नसंशयः। निशाचरपतिध्वंस निस्त्रैगुण्यदवानलः। ह्रीङ्कारो हुङ्कारतनो ह्रीं मनाकृष्टाट्टहासः। हव्यवाहो हेमनिभो महाहैमवतीसुतः। क्रोधा क्रोधः क्रोढहस्तः तपनोडुपकुण्डलः। अक्रूरान्तर्गतः श्रीमान् अक्रमारिसुविक्रमः। अशोकशोकहरणः आशीर्वादप्रदायकः। आश्रमः श्रमदानश्च आश्रितः करुणाश्रयः। वेदवेदाङ्गसम्पूज्यः वर्चस्वी ब्रह्मवर्चस्वी। वैद्यपूर्वः वैद्यवरः वेद्यो महावैद्यनाथः। भद्रमूर्ति भद्रकीर्ति महिषभद्रासनाङ्गः। रुद्रप्रियः रुद्रमूर्ति रौद्रभद्रकाळीप्रियः कालिकात्मः बलाध्यक्षः कालीकूलीसमावृतः कूलीकुन्दारण्यराजः कौळमार्गक्रियापदः मायाभोगफलकामः वामसेव्य इभेक्षणः मायामोहिनी वरद मृणालो मदगर्वितः देवदेवेश निर्भिन्नो देवाङ्गो वेदवित्कविः देवलोकपुराणेश प्रत्यक्षवर्तिष्णो ध्रुवः सनकादिऋषिध्येयः नारदादिसुकीर्तितः तण्डुमद्दळताळज्ञो नर्तनावतारसुरः कुक्षिकल्पसिद्ध्यर्थ प्रज्ञानगुणदायकः कुण्डलिनीतल्पस्थितः भवसागरतारणः नाट्यप्रियो नाट्यतनो नानाभरणभूषितः नर्तनावतारस्वामी नारायणपदार्चितः। सामभेददण्डप्रदो सामरस्य परायणः सदा सुमुखो हंसाङ्गो हंसयोगप्रचारकः कर्मा कर्मनियुक्ताङ्गो कृशकाश्यपपूजितः कर्पूरतिलकाञ्चित चाम्बेयकुसुमप्रियः अश्वनीक्षेत्रनिर्मग्न अश्वारूढः पुरातनः ससुरासुरसुरक्ष साम्राज्यप्रदानाद्भुतः नेमिसूनो सेवकाङ्गः कामी कर्ता कृतागमः गभस्तिहस्तगर्भस्थ गम्भीरगगनचारी वासुदेवः पुण्यफलः वासवानुजतत्परः वानवासी बद्धश्रद्धः विशालजनप्राप्यवान् गानप्रियः गानलोल गायकरत्नदायकः गानगन्धर्वसंसेव्य गानसुमार्चनप्रीतः महासेनः सेनकरो महानर्तनसाक्षिणः नृत्तनृत्यनाट्यवरो नर्तनाङ्गप्रदर्शनः पद्मदेवः पद्मपूरः पद्ममाल्याविभूषणः पवनानलश्रेष्ठाङ्ग पवमानसूक्तार्चितः नित्यश्च ईश्वरः शुद्ध धर्मव्यापिनः शाश्वतः अमृतेनाप्लुततीर्थ आद्यवरेण्याभयः त्र्यम्बकदेव मनोज्ञः त्रैगुण्यमनोनुकूलः भूमेश भौमरूपश्च भूतादिपरिसेवितः। विराजो वीरपुरुष सहस्राक्षः सहस्रजित् भूमेश भौमरूपश्च भूतादिपरिसेवितः पुरोहितः देवपतिः त्रैगुण्यपुरुषोत्तमः ज्वलन्तः पिङ्गळजटा मकुटकुण्डलधृतः विराडो विजयः दिव्यो जय विजयसेवितः उतामृतश्च ईशानः ईति बाधाप्रशमनः आदिदेवो देवभडो देवसेनाधिनायकः यज्ञमदन्वतसन्दो वसन्तो हव्यवाहनः रूपरसगन्धस्पर्शः तर्कविज्ञानसम्बदः राजवैश्यशूद्रतनो ब्राह्मणक्षत्रियमनुः दशदिशि वदनाङ्गो दशभुजश्रीदेशिकः दर्शपूर्णमासस्वाहा दार्शनिककुलदेवः प्रणवाकारः ह्रीङ्कारः प्रत्यक्षप्रवणप्रियः प्रणवार्थप्रदानेश प्राणप्रयाणरक्षकः इह वासः महाश्वासः ग्रहग्रहणसंसेवितः महावक्त्रः नीलबालः हुङ्कारार्णवनाडिकः फालचन्द्रार्कलोचनः शैलनिलयकेसरी शक्तगात्राग्निपीठस्थ रक्तवसनकोमलः मत्तकुञ्जरसञ्जारी वित्तफलप्रदायकः सप्तमः सप्तनिलयः सच्चिदानन्दरूपिणः। रससारज्ञसन्तुष्ट रससंस्थितसुन्दरः। तरुपल्लवपुष्पश्च फलरूपगुणान्वितः। बिन्दुनादज्ञविमलः नादश्रवणफलदः। कृपासागरमध्यस्थ करुणार्णवक्रियावरः। मन्द्रमुखरिताह्लाद मनुसिद्धिप्रदशीलः। मेघनिलयमेरुस्थ मेधावीमयभूषणः। सुखस्थस्थितिलक्षणः चलनिश्चलनिर्गुणः। सगुणात्मकगुणाकारः सङ्गनिसङ्गसाक्षिणः। वेदतत्त्वज्ञवैभवः भक्तिमुक्तिप्रदायकः। मन्द्रयज्ञः तन्द्रयज्ञः त्रयसिद्धिस्थसारज्ञः। त्रिपुरेशपुरैश्वर्य कवचत्रयसंयुक्तः। तर्कवादात्मशास्त्रज्ञः अर्ककोटिसमप्रभः। कृत्तिकातारसंयुक्तः कृत्तिवासकलायुतः। लवणप्रियः खड्वाङ्गो श्रवणसङ्गीतलोलः। करकङ्गणरम्याङ्गः तरुपल्लवचरणः। वरनेत्रसरोरुह किरीडमणिचकितः। रत्नभूषणदेवांशो स्वप्नदर्शनकारकः। पुष्पसौरभ्यसुदेह भूषितः हेमपादुकः। क्षेत्रनिलय क्षेत्रज्ञ क्षेत्रपालादिपूजितः। शशाङ्गशेखरप्राणः शास्त्रसहोदरदेवः। भूमध्यगापभरण मृगलोचनभ्रमरः। कमलार्चितस्वामी करकाशोभक्षितीशः। गीतामृतश्रवणाङ्ग वीतशोककलान्वितः। क्रयविक्रयसन्तुष्ट क्रयसाक्षिणकारकः। भवनबन्धकवैभवः भवरोगविमोचकः। भाग्यप्रदभाग्यतारः भाग्यदेवनन्दनादेवः। शुक्रविशुक्रदाक्षिण्य चक्ररूपभयङ्करः। सुमुखः सुस्मितदेह सुवासनार्चनप्रियः। कुलसन्तापनिर्भिन्नः कुलनायकसारथी। कुलतन्द्रकुलमोह कौळमार्गप्रपूजितः। कुलनिर्मितसारङ्ग कौळसारः सारमतिः। विहगवेगः वेदाङ्गो विन्ध्याचलस्थप्रवरः। परतत्परफलदः पराशरात्मपुङ्गवः। गूळपायससम्प्रीत नेत्रहृद्रोगनाशकः। कण्ठाभरणधराङ्गो चण्डालकुलदेवता। घृतपायससुप्रीतः चन्दनांशच्चन्द्रधारी। कुजसल्लापरक्ताङ्गो अजपालसमर्चितः। धैर्यदस्थैर्यदप्रेम हविस्सान्नप्रियमना। बुधांशो बोधवरदो बोधशून्यनिवारणः। हरिताम्बरविद्यांशो क्षीरपायससम्प्रीतः। गुरुतमो वटवृक्षो गूढमन्दस्मितवरः। सुज्ञानविज्ञानप्रदो सन्दानसन्तोषप्रदः। शुक्रदेवः विशुद्धात्मा शुक्रदाक्षिण्यधवलः। घृतान्नमानसश्रेय गेहवैवाहिकप्रदः। शनैश्वरार्प्रमोदाङ्गः शाश्वतश्रीश्रविष्ठाङ्गम्। तिलमाषान्नमनाङ्गः नीलधरायुर्वर्धकः। दुर्वायुक्तमलाधारः सर्वसर्पदोषहरः। राहुबलबाहुबलः रत्नसौवर्णशृङ्खलः। दर्भाकुर्चभयभ्रंश दयाकरकेतुमयः। चित्रवस्त्रविविक्ताङ्गो पुत्रदः मोक्षदः सूत्रः। विहाय स प्रियः साधु पूर्णचन्द्रनिभाननः। विश्वहस्तः पाशहन्त्र पशुपालप्रियं वदः। ज्ञानविज्ञानसंवेद्य सुज्ञानः परिदेशिकः। सर्वभूतपरित्राणः सकलेश हलायुधः। अतलं यो परब्रह्म सुतलं यो परं तपः वितलं यो परमेशः रसातलं यो चिरं नृपः। ढम्भग्नो आढम्बराङ्ग डामर्यादिभिरावृतः अद्रिवासेन्द्रियासक्तः आदित्यांशः सभाकरः। शान्ताकारः शत्रुनाश शरभेन्दुशुभेक्षणः शाश्वतः शम्भुराराध्यो शरणागतपालकः। सन्तुष्टः सिंहरूपश्च ज्येष्ठः श्रेष्ठकनिष्ठिकः इष्टः शिष्टदुष्टदूरः नैष्ठिकब्रह्मचारिणः। देवाङ्गो देवभरतो देवादिदेवसेवितः देवादिदेवो दैवज्ञो महादेवसुनन्दनः। गम्भीरो गगनान्तस्थ गणेश्वरसहोदरः विहगवाहनवरो विश्वानन्दकरो व्ययः। भूतः भूतभवन्नाथ भुवनत्रयसन्नुतः भवन्नादिभवः सर्वे भोगानन्दः भवोद्भवः। हेमाङ्गो हुतभुद्भोक्ता हैमवती प्रियङ्करः हुङ्कारः केवलाचार्यः कैवल्यपरदायकः। रजताद्रिनिभः पुण्यः रावणान्तकहृत्प्रियः रसज्ञो रामविरामो रासक्रीडामनप्रियः। चन्दनद्रवलिप्ताङ्गो चन्द्रानननिभाननः मन्दारकुन्दधवलः सुन्दोपसुन्दपूजितः। अम्बिकातनयः शम्भो अबलानुतसन्निभः अम्भोरुहाक्षः सुमुखो शुम्भत्वहरसम्भवः। दक्षध्वंसो शिक्षकरो दक्षिणामूर्तितनूजः लाक्षावर्णो दक्षकरो द्राक्षारसप्रियः शिवः। चिन्ताशोकपरिध्वंसी चिन्तामणिसमप्रभः सन्तापहर सत्यार्थी सन्तानसुखदायकः। केदारवनसञ्चारी किरातकुलसम्भवः कन्दर्पदर्पदूरात्मन् कुङ्कुमाङ्कितशरीरः। देवर्षिगणसम्पूज्य देवरथस्तमन्मथः देवदेवः सुराध्यक्ष देवदेवः पुरन्दरः। वाग्मी वाग्भटचैतन्य वागीश्वरेश्वरी प्रियः वाचस्पतिर्वाङ्मयार्यः वाचामगोचरप्रभुः। चराचरजगन्नाथ चारुरूपः महाद्भुतः चित्रचित्रान्नसम्प्रीतः विचित्रहेमविग्रह। मत्तनागप्रियो वत्स नागारिवाहनो वरः नागरत्नधरः श्यामः नागारिवाहनो वरः। पञ्जाननः देवसूनु पञ्चभूतः समन्वितः पञ्चकरः सेव्यमानो पञ्चामृतप्रियबुधः। मनुरूपो मन्द्ररूपो मानवादिसंरक्षकः मृडाभो मृगधराङ्गो महावीरेन्द्रवरदः। धनुर्धरोधराध्यक्षो धनधान्यप्रदायकः धर्माङ्गो धर्मनीतिज्ञो धर्मदेवः यमाग्रजः। योगीश्वरो योगफलः योगीन्द्रेश्वरसन्नुतः यज्ञप्रियो यज्ञकर्ता यज्ञः यज्ञीक्रियाप्रदः। धतिप्रियो दण्डदाता दण्डकारण्यसम्भवः दानो ध्यानमहात्तेजो दानधर्मकरोत्तमः। कामेश कामदेवेश कामसञ्जीवनौषधी कौशिकमुनिसेवित कृपाकराब्जमोदकः। जिष्णुप्रियो विष्णुमाभो जात्यातीतप्रवर्तकः जनसम्मतवपुश्री जरामरणनाशकः। कालाकालगानलोलः कालभैरवपूजितः कनत्किङ्किणिधराङ्गो कान्तः कादम्बरीप्रियः क्रौञ्चगीतप्रीतमनः कौमारहृदयप्रियः कोसलेन्द्रप्रीतशौरी कोकशास्त्रपराङ्गतः चित्रकूटाद्रिसञ्चारी चित्रगुप्तसमर्चितः चित्राचित्रविचित्राङ्गो छात्रविज्ञानदायकः शास्त्रज्ञो शास्त्रज्ञत्राणः पुत्रपौत्रप्रदायकः सूत्रपाणी सूत्रधरो वेत्रपाणिश्च सुगात्रः कल्पेशः कल्पनीतिस्थ कल्पान्तः कालरक्षितः कल्पवर्यो कल्पपूज्यो कल्पगुणः कल्पद्रुमः सहस्रदलपद्मस्थ सायुधधरपुङ्गवः सप्तवह्निः प्रियानन्द षड्जस्वरस्थमूर्तिमान् ऋषभवाहनः सन्दो ऋषिकेशः ऋषिप्रियः ऋतुकालश्रेष्ठतमः ऋषभस्वरकोमलः गगनचारी सुस्वच्छ गन्धर्वकिन्नरप्रियः गानलोलः भूगर्भस्थ गान्धारस्वरसंयुतः। मन्द्रप्रियतन्द्ररूपः मन्द्रिणीपरिसेवितः मन्द्रसारस्वतत्तत्त्व मध्यमः प्रतिमध्यमः पञ्चाङ्गो पञ्चभूतश्च प्रपञ्चीकरणप्रियः पञ्चप्राणप्रदः पूर्ण पञ्चमस्वरतोषितः धन्यश्च दानवप्रीतः धीरशूरपराक्रमः धरासुरधाराप्रियः दैवतस्वरधीमतः नीलाम्बरः सुवेषाढ्य नीलग्रीवः समर्चितः निरञ्जनः रामसेव्यो निषादज्ञानकैशिकी पद्मपादः पद्मनाभः पद्मेश्वरकृपालयः पद्माङ्गो पङ्गविदूरो पङ्गनिर्मार्जनपडुः भाषको भाषाशास्त्रज्ञो भाषाभाष्यसुपण्डितः भैरवीपुत्रसत्पुत्रो भैषज्याङ्गोऽभिषग्वरः मन्द्रसारः शास्त्रसारः मन्द्रतन्द्रादिसेवितः स्तुतिप्रीतो स्तोत्रकरो श्रीशास्तानुजस्वतन्त्रः सङ्गासङ्गविविक्ताङ्गो सङ्घपरित्यागबालः शृङ्गी सारङ्गनहुषो भृङ्गी अङ्गीरसोर्जितः देवदेव परं देवः भुवनेश्वरी सुपुत्रः दानज्ञो ध्याननिरतो दीनजनपरित्राणः परित्राणपरायणो परिज्ञानप्रदायकः पाशायुधधृतकरो पशुपाशविमोचकः। अद्वेष्टा निरहङ्कारः आशापाशविशेषतः समदुःखः सदानन्दो ससुखक्षमसन्तुष्टः अर्पितः आत्मनो बुद्धि आञ्जनेयोत्तमः सखः आत्मसन्तृप्तमैत्रेय आत्मीयारोग्यदायकः ज्ञानेश्वरः ज्ञानऋषिः ज्ञानसप्ताहयज्ञभुक् अज्ञानतिमिरान्धकः आदिक्षान्तवर्णमयः सङ्गीतशास्त्रनिमग्न गीतामृतरसप्रियः श्रौतस्मार्तविहितात्मा शशिशेखरमन्मथः यागधर्मशुश्रूषाङ्ग यमयोगवासुकीशः धर वसुधरामूर्ति धीरप्रत्यक्षप्रमाणः वेदाभ्याससुधर्मज्ञ वेदानुमानतक्षकः ध्रुवात्मा नियमयोगो धारणगुणपवनः दानः श्रवणगुणाङ्गो दीनसमयोगासनः आपोपमानवसन्तः अक्रूरहृत्कार्कोटकः तापसः ग्रहणबुद्धिश्च तमसो अहसो वसुः शब्दागमाग्निमूर्तिश्च शङ्खप्राणायामयोगः सत्यधर्मः ऊहगुणो सात्विकाकाशमातली अर्थापत्तिः प्रत्याहारो अनिलो गुलिको हरि। क्षमक्षामहरापोः क्षत्रियगुणसम्भवः पद्मनागध्यानयोगो प्रत्यूषः सूर्यदेवता। भयाकरार्थविज्ञानो दानावानलनायकः महापद्मानुपलब्धि महाहोतः सुधारणः अनुरूपावतारक जनवर्धननाशकः चित्तपरिवर्तनतत्परः सर्वसत्तायमूर्तये। अदृश्यवसने देव दृश्यमाध्यमरूपावतारक सर्वावरणरूपेश चित्तवर्तितत्परः शुभाचार्यो योगाचार्यो लोभनाशार्तिनाशकः प्रभासोऽह्नन्धसमाधि तत्त्वज्ञानैति हृच्छन्द्रः देवतत्त्वज्ञानैति हृच्छन्द्रः। ॐ नमो इति। इति श्रीमहापुण्यपुराणे श्रीमहाविष्णुनारदसंवादे पुण्यप्रकाशकलितं ललितं महितं शुभं वलप्पाडुपुळियम्पुळ्ळि श्रीविष्णुमायस्वामि दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ तत्सत्।